नमो नमः प्रथमं सुभाषितम् हंसश्वेतो बकश्वेतः को भेदो बकहंसयोः बकः। नमो नमः द्वितीयं सुभाषितम् आशानाममनुष्याणा काचिदाश्चर्यशृङ्खला यया बद्धा प्रधावन्ति मुक्तास्तिष्ठन्ति पङ्गुवत् तृतीयं सुभाषितम् अपि स्वर्णमयी लङ्का न मे लक्ष्मणरोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी नमो नमः चतुर्थं सुभाषितम् सदयं हृदयं यस्य भाषितं सत् त्यभूषितम् कायः परहिते यस्य कलिस्तस्य करोति किम् पञ्चमम् सुभाषितम् ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति ुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम् नमो नमः षष्ठं सुभाषितम् न त्वहं कामये राज्यं न स्वर्गं नापुनर्भवम् कामये दुःखतप्तानां प्राणिनामार्तिनाशनम् सप्तमं सुभाषितं कात्वं बाले काञ्चनमाला कस्याः पुत्री कनकलतायाः किं ते हस्ते तालीपत्रं का वा रेखा काखा गाघ अष्टमं सुभाषितम् जम्बूफलानि पक्वानि पतन्ति विमले जले कपिकम्पितशाखाया नमो नमः अद्यतनसुभाषितम् नाहं जानामि केयूरे नाहं जानामि कुण्डले नू त्वभिजानामि नित्यं पादाभिवन्दनात् उत्साहो बलवानार्य नास्त्युत्सात्परं बलं सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम् नमो नमः एकादशं सुभाषितम् यद्यदाचरति श्रेष्ठः तत् तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते द्वादशं सुभाषितम् प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ती बुद्धिः सा पार्थसात्विकी नमो नमः त्रयोदशं सुभाषितम् सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियम् प्रियं च नानृतं ब्रूयात् एष धर्मः सनातन चतुर्दशं सुभाषितम् एतदेव हि पाण्डित्यम् एषा चैव कुलीनता एष एव परो धर्मः यादूनतरोऽव्यय नमो नमः पञ्चदशं सुभाषितम् कृष्णो रक्षतु मां चराचरगुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहता कृष्णाय तस्मै नमः कृष्णादेवसमुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे भक्तिरचञ्चलास्तु भगवन् हे कृष्ण तुभ्यं नमः षोडशं सुभाषितम् विना वेदं विना गीता विना रामायणीं कथां विना कविं कालिदासं भारतं भारतं नहि सप्तदशं सुभाषितम् खलः करोति दुर्वृत्तं नूनं फलति साधुषु दशाननो हरत्सीतां बन्धनं तु महोदधे नमो नमः अष्टादशं सुभाषितम् काव्यशास् विनोदेन कालो गच्छति धीमताम व्यसनेन तु मूर्खाणां निद्रया कलहेन वा नवदशं सुभाषितम् शशिना च निशा निशया च शशि शशिना निशया च विभाति नभः पयसा कमलं कमलेन पयः पयसा कमलेन विभाति सरः नमो नमः विंशतितमं सुभाषितं विद्याविवादाय धनं मदाय शक्तिः परेषां परपीडनाय खलस्य साथोर्विपरीतमेतत्, ज्ञानाय दानाय च रक्षणाय एकविंशतितमं सुभाषितम् परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थमिदं शरीरम् नमो नमः द्वाविंशतितमं सुभाषितम् विद्या ददाति विनयम् विनयाद्यातिपात्रतां पात्रत्वाद् धनमाप्नोति धनाद्धर्मस्ततः सुखं त्रयोविंशतितमं सुभाषितम् गौरवं प्राप्यते दानात् न तु तस्य सञ्चयात् स्थितिः उच्चैः पयोदानां पयोधीनाम् अधस्थितिः नमो नमः चतुर्विंशतितमं सुभाषितम् सुलभा पुरुषाः राजन् सततं प्रियवादिनः प्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः पञ्चविंशतितमं सुभाषितम् यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किं लोचनाभ्यां विहीनस्य करिष्यति षड्विंशतितमं सुभाषितम् उदये सविता रक्तो रक्तश्चास्तमये तथा सम्पत्तौ च विपत्तौ च महतामेकरूपता विंशतितमं सुभाषितम् शैले शैले न माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने नमो नमः अष्टाविंशतितमं सुभाषितम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमोह रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलय सदा भवतु मे भो राम मामुद्धर नवविंशतितमं सुभाषितम् पद्माकरं दिनकरो विकचीकरोति चन्द्रो विकासयति कैरवचक्रवाळम् नाभ्यर्थितो जलधरोऽपि जलं ददाति सन्तः स्वयं परहिते निहिताभियोगाः नमो नमः त्रिंशत्तमं सुभाषितम् रात्रिर्गमिष्यति भविष्यति सुप्रभातं भास्वानुदेश्यति हसिष्यति पङ्कजश्रीः एवं विचिन्तयति कोशगते द्विरेभे हा हन्त हन्त नलिनीं गज नमो नमः एकत्रिंशत्तमं सुभाषितम् न कश्चिदपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीया बुद्धिमान् द्वात्रिंशत्तमम् सुभाषितम् भगीरथो नयत् गङ्गां नूमानब्धिमतरत् दुष्करं किम् महात्मनाम् त्रयस्त्रिंशत्तमम् सुभाषितम् निन्दन्तु नीतिनिपुणा यदि वा स्तुवन्तु लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम् अद्यैव वा मरणमस्तु युगान्तरे वा, मर वा न्यायात्पथः प्रविचलन्ति पदं न धीराः